रोमृगजुरावाः स्वस्तिनः पूहा विश्ववेदाः स्वस्ति नस्तारक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातुः हरिः ॐ स्वस्ति सामवेदप्रिये सामवेदमवधारय हरिः ॐ अग्नाय हरिः ॐ स्वस्ति सामवेदप्रियेष्टयजुर्वेदमवधारय देवोऽवस्तुभिः प्राप्रयति श्रेष्ठतमाय कर्मणि हरिः ॐ स्वस्ति अथर्ववेदप्रिये अथर्ववेदमवधारय नो देवी रविष्टय आहो भवन्त वीतये शून्योरभिस्रावन्तुनः हरिः ॐ स्वस्ति उपनिषत्प्रिये उपनिषदवधारय ॐ ईशावास्यमिदं सर्वं यत्किञ्चिदगत्यां जगत् तेन त्यक्तेन भुञ्जीराकृतकस्तसद्धनम् हरिः ॐ स्वस्ति स्तोत्रप्रिये स्तोत्रमवधारय वन्दे देव उमापतिं सुरगुरुं वन्दे वन्दे मुकुन्द प्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करं हरिः ॐ स्वस्ति कीर्तनप्रिये कीर्तनमवधारय